वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सवितारथेन देवो जाति भुवना विपश्यन्नो अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुकृतम् कद्रुद्राय प्रचेदसे मेढुष्टमाज्यतव्यते भोते मसन्तमकम् हृदे अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते सूर्याय नमः। चन्द्रारिष्टेन सम्प्राप्ते चन्द्रपूजाम् च कारयेतु चन्द्रध्यानम् प्रवक्ष्यामि मनः पीडोपशान्तये ओम् अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते चन्द्राय नमः। कुजारिष्टेन सम्प्राप्ते कुजपूजाम् च कारयेतु कुजध्यानम् प्रवक्ष्यामि रोगपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते अंगारकाय नमः। बुधारिष्टेन सम्प्राप्ते बुधपूजाम् च कारयेतु बुधध्यानम् प्रवक्ष्यामि बुद्धिपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते बुधग्रहाय नमः। ओम् गुरुवरिष्टेन सम्प्राप्ते गुरुपूजाम् च कारयेतु गुरुध्यानम् प्रवक्ष्यामि पुत्रपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते बृहस्पतिग्रहाय नमः। शुक्रारिष्टेन सम्प्राप्ते शुक्रपूजाम् च कारयेतु शुक्रध्यानम् प्रवक्ष्यामि पत्नीपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते शुक्रग्रहाय नमः। शन्यरिष्टेन सम्प्राप्ते शनिपूजाम् च कारयेतु शनिध्यानम् प्रवक्ष्यामि प्राणपीडोपशान्तये नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते शनैश्चराय नमः। राह्वरिष्टेन सम्प्राप्ते राहुपूजाम् च कारयेतु राहुध्यानम् प्रवक्ष्यामि नेत्रपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते राहुग्रहाय नमः। केत्वरिष्टेन सम्प्राप्ते केतुपूजाम् च कारयेतु केतुध्यानम् प्रवक्ष्यामि ज्ञानपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते केतुगणाय नमः। ओम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् शन्यरिष्टेन सम्प्राप्ते शनिपूजाम् च कारयेतु शनिध्यानम् प्रवक्ष्यामि प्राणपीडोपशान्तये अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते शनैश्चराय नमः। नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् अधिदेवताः प्रत्यधिदेवताः सहिताय ओम् नमो भगवते शनैश्चराय नमः।